श्रीहनुमान् वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीवडवानलहनुमानदेवता मम समस्तरोगप्रशमनार्थ आयु आरोग्य ऐश्वर्य ऐश्वर्याभिवृद्धयर्थ समस्तपापक्षयार्थ सीता सीतारामचन्द्रप्रीत्यर्थ स्तोत्र जपमहं करिष्ये ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रगटपराक्रम सकलदिन्मण्डलयशोवितान नीकृतजगत्रितय वज्रदेह रुद्रावतारलङ्कापुरी दहन उमामलमन्त्र उद्धिबन्धनदशिरः कृतान्तकसीताश्वसन वायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणनन्दकर कपिसैन्यप्राकार सुग्रीवसाय रणपर्वतोत्पाटन कुमारब्रह्मचारिणगम्भीरदान सर्वपापग्रहवारण सर्वज्वरोच्चाटन डाकिनी विद्मंसनः ॐ ह्रां ह्रीं नमो भगवते महावीरवीराय सर्वदुःखनिवारणाय ग्रहमण्डल सर्वभूतमण्डल मंडलोच्चाटन भूतज्वर एकाहिकज्वर व्याहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरा न छिन्दी यक्षब्रह्मराक्षसभूतप्रेतपिशाच्च उच्चाटय उच्चाटय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 सौं एहि श्रीमहाहनुमते श्रवणचक्षुरभूतानां शाकिनीडाकिनीनां विषमदुष्टानां सर्वविषं हर हर आकाशभुवन छेदय छेदय भेदय भेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय ॐ हुं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्चाटनपरबलम् क्षोभय क्षोभय सकलबन्धनमोक्षण कुरु कुरु शिरः शूलगुल्मशूल सर्वशूलनिर्मूलय निर्मूलय नागपाशानन्तवासुकि तक्षक करकोटककालियान का यक्षकुल जलगत बिलगत रात्रिं दिवाचर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा राजभय चोरभय छेदय छेदय परमन्त्रपरयन्त्रपरतन्त्रपरविद्याच्छेदयछेदय स्वमन्त्रस्वयन्त्रस्वतन्त्रस्वविद्याः प्रकटय प्रकटय सर्वारिष्टं नाशय सर्वशत्रुन्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा इति विभीषणकृतम् हनुमान वडवानलस्तोत्रं सम्पूर्णम्